Harihi Om Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Simple meaning of Dashakam 52, Sloka 8. Brahma saw that all of them were actually you. He saw you as the Supreme Lord, resting on Adisesha, with Goddess Lakshmi near you and sages like Sanaka worshipping you. தசகம் 52 ஸ்லோகம் 8 எளிய அர்த்தம். பிரம்மா எல்லா இடங்களிலும் நாராயணன் வடிவங்களை பார்த்தார். அதில் உன்னை ஆதிசேஷனில் யோக நிதிரையில் கிடப்பதாகவும் லக்ஷ்மி தேவியுடன் இருப்பதாகவும் கண்டார். श्रीमन् नारायणीयं दशकं 52 श्लोका 8 प्रत्येकमेव कमला परिलालित अङ्गान् कमला परिलालिताङ्गान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयन अभिरामान् भोगीन्द्रभोगशयनान् नयनाभिरामान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रशयनान् नयनाभिरामान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनक आदियोगी लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूः भवतः ददर्श कमलभूर्भवतो ददर्श व्यासेवितान् कमलभूर्भवतो ददर्श लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श
प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श